द्रां दत्तं वन्दे दशातीतं दयाभेदहनं दमं दक्षं दरघ्नं दस्युघ्नं दर्शं दर्पहरं दवं द्रां दातारं दारुणं दान्तं दास्यादं दानतोषणं दानं दावप्रियं दावं दासत्रं दारवर्जितं द्रां दीप्तं दिवसपं दिस्तं दिव्ययोगं दिगम्बरं दिव्यं दिष्टं दिनं दिश्यं दिव्याङ्गं दिर्जिदार्जितं द्रां दीपनं दधितं दीप्तं दीर्घं दीपं च दीप्तगुं दीनसेव्यं दीनबन्धुं दीक्षादं दीक्षितोत्तमं द्रां दुर्नेयं दुर्गहं दुर्गं दुर्गेशं दुःखभञ्जनं दुष्टघ्नं दुग्धपं दुःखं दुर्वासोग्र्यं दुरासदं द्रां दूतं दूतप्रियं दुष्यं दुःशत्रं दोषितरजपं दूरं दुरतमं दुर्भावं दुरागं च दुरङ्गमं द्रां देवार्चजं देवपं देवं देयज्ञं देवदोत्तमं देहज्ञं देहिनं देशं देशिकं देहीवनं द्रां दैन्यं दैन्यहरं देवं दैन्यतं देविकान्तकं दैत्यघ्नं देवतं दैर्घ्यं देवज्ञं देहिकार्दितं द्रां दोषघ्नं दोषदं दोषं दोषित्रं दोषद्वान्विदं दोषज्ञं दोपहं दोषे बन्धुरदोर्ज्ञं तदोहदं द्रां दौरात्मज्ञं दौरमनस्यं हरं दौर्भाग्यमोचनं दोष्टत्रं दोश्चकुलं दोषं हरं द्यौरदभञ्जनं द्रां दण्डज्ञं दण्डिनं दण्डं दर्पघ्नं दम्भिशासनं दन्त्यासं दन्तुरं दंशिघ्नं दण्डज्ञं च दण्डनं द्रां अनन्तानन्तनामानि सन्ति ते मन्तविक्रमं वेदाम्बे चकितो यत्र नुर्वादुर्हुग्गका कथा द्रां दत्तं वन्दे दशातीतं दयाभेदहनं दमं दक्षं दरघ्नं दस्युघ्नं दर्शं दर्पहरं दवं द्रां दातारं दारुणं दान्तं दास्यादं दानतोषणं दानं दावप्रियं दावं दासत्रं दारवर्जितं द्रां दीप्तं दिवसपं दिस्तं दिव्ययोगं दिगम्बरं दिव्यं दिष्टं दिनं दिश्यं दिव्याङ्गं दिर्जिदार्जितं द्रां दीपनं दधितं दीप्तं दीर्घं दीपं च दीप्तगुं दीनसेव्यं दीनबन्धुं दीक्षादं दीक्षितोत्तमं द्रां दुर्नेयं दुर्गहं दुर्गं दुर्गेशं दुःखभञ्जनं दुष्टघ्नं दुग्धपं दुःखं दुर्वासोग्र्यं दुरासदं द्रां दूतं दूतप्रियं दुष्यं दुःशत्रं दोषितरजपं दूरं दुरतमं दुर्भावं दुरागं च दुरङ्गमं द्रां देवार्चजं देवपं देवं देयज्ञं देवदोत्तमं देहज्ञं देहिनं देशं देशिकं देहीवनं द्रां दैन्यं दैन्यहरं देवं दैन्यतं देविकान्तकं दैत्यघ्नं देवतं दैर्घ्यं देवज्ञं देहिकार्दितं द्रां दोषघ्नं दोषदं दोषं दोषित्रं दोषद्वान्विदं दोषज्ञं दोपहं दोषे बन्धुरदोर्ज्ञं तदोहदं द्रां दौरात्मज्ञं दौरमनस्यं हरं दौर्भाग्यमोचनं दोष्टत्रं दोश्चकुलं दोषं हरं द्यौरदभञ्जनं द्रां दण्डज्ञं दण्डिनं दण्डं
दर्पघ्नं दम्भिशासनं दन्त्यासं दन्तुरं दंशिघ्नं दण्डज्ञं च दण्डनं द्राम् अनन्तानन्तनामानि सन्ति ते मन्तविक्रमं वेदाम्बे च किदो यत्र नुर्वादुर्हुग्गका कथा द्रां दत्तं वन्दे दशातीतं दयाभेदहनं दमं दक्षं दरघ्नं दस्युघ्नं दर्शं दर्पहरं दवं द्रां दातारं दारुणं दान्तं दास्यादं दानतोषणं दानं दावप्रियं दावं दासत्रं दारवर्जितं द्रां दीप्तं दिवसपं दिस्तं दिव्ययोगं दिगम्बरं दिव्यं दिष्टं दिनं दिश्यं दिव्याङ्गं दिर्जिदार्जितं द्रां दीपनं दधितं दीप्तं दीर्घं दीपं च दीप्तगुं दीनसेव्यं दीनबन्धुं दीक्षादं दीक्षितोत्तमं द्रां दुर्नेयं दुर्गहं दुर्गं दुर्गेशं दुःखभञ्जनं दुष्टघ्नं दुग्धपं दुःखं दुर्वासोग्र्यं दुरासदं द्रां दूतं दूतप्रियं दुष्यं दुःशत्रं दोषितरजपं दूरं दुरतमं दुर्भावं दुरागं च दुरङ्गमं द्रां देवार्चजं देवपं देवं देयज्ञं देवदोत्तमं देहज्ञं देहिनं देशं देशिकं देहीवनं द्रां दैन्यं दैन्यहरं देवं दैन्यतं देविकान्तकं दैत्यघ्नं देवतं दैर्घ्यं देवज्ञं दैहिकार्दितं द्रां दोषघ्नं दोषदं दोषं दोषित्रं दोषद्वान्विदं दोषज्ञं दोपहं दोषे बन्धुरदोज्ञं तदोहदं द्रां दौरात्मज्ञं दौरमनस्यं हरं दौर्भाग्यमोचनं दोष्टत्रं दोश्चकुलं दोषं करं द्यौरदभञ्जनं द्रां दण्डज्ञं दण्डिनं दण्डं दर्पघ्नं दम्भिशासनं दन्त्यासं दन्तुरं दंशिघ्नं दण्डज्ञं च दण्डनं द्रां अनन्तानन्तनामानि सन्ति ते मन्तविक्रमं वेदाम्बे च किदो यत्र नुर्वादुर्हुग्गका कथा द्रां दत्तं वन्दे दशातीतं दयाभेदहनं दमं दक्षं दरघ्नं दस्युघ्नं दर्शं दर्पहरं दवं द्रां दातारं दारुणं दान्तं दास्यादं दानतोषणं दानं दावप्रियं दावं दासत्रं दारवर्जितं द्रां दीप्तं दिवसपं दिस्तं दिव्ययोगं दिगम्बरं दिव्यं दिष्टं दिनं दिश्यं दिव्याङ्गं दिर्जिदार्जितं द्रां दीपनं दधितं दीप्तं दीर्घं दीपं च दीप्तगुं दीनसेव्यं दीनबन्धुं दीक्षादं दीक्षितोत्तमं द्रां दुर्नेयं दुर्गहं दुर्गं दुर्गेशं दुःखभञ्जनं दुष्टघ्नं दुग्धपं दुःखं दुर्वासोग्र्यं दुरासदं द्रां दूतं दूतप्रियं दुष्यं दुःशत्रं दोषितरजपं दूरं दुरतमं दुर्भावं दुरागं च दुरङ्गमं द्रां देवार्चजं देवपं देवं देयज्ञं देवदोत्तमं देहज्ञं देहिनं देशं देशिकं देहीवनं द्रां दैन्यं दैन्यहरं देवं दैन्यतं देविकान्तकं दैत्यघ्नं देवतं दैर्घ्यं देवज्ञं दैहिकार्दितं द्रां दोषघ्नं दोषदं दोषं दोषित्रं दोषद्वान्विदं
दोषज्ञं दोपहं दोषेन् बन्धुरदोज्ञं तदोहदम् द्रां दौरात्मज्ञं दौरमनस्यं हरं दौर्भाग्यमोचनं दोष्टत्रं दोश्चकुलं दोषं हरं द्यौरदभञ्जनं द्रां दण्डज्ञं दण्डिनं दण्डं दर्पघ्नं दम्भिशासनं दन्त्यासं दन्तुरं दंशिघ्नं दण्डज्ञं च दण्डनं द्रां अनन्तानन्तनामानि सन्ति ते मन्तविक्रमं वेदाम्बे चकितो यत्र नुर्वादुर्हुग्गका कथा द्रां दत्तं वन्दे दशातीतं दयाभेदहनं दमं दक्षं दरघ्नं दस्युघ्नं दर्शं दर्पहरं दवं द्रां दातारं दारुणं दान्तं दास्यादं दानतोषणं दानं दावप्रियं दावं दासत्रं दारवर्जितं द्रां दीप्तं दिवसपं दिस्तं दिव्ययोगं दिगम्बरं दिव्यं दिष्टं दिनं दिश्यं दिव्याङ्गं दिर्जिदार्जितं द्रां दीपनं दधितं दीप्तं दीर्घं दीपं च दीप्तगुं दीनसेव्यं दीनबन्धुं दीक्षादं दीक्षितोत्तमं द्रां दुर्नेयं दुर्गहं दुर्गं दुर्गेशं दुःखभञ्जनं दुष्टघ्नं दुग्धपं दुःखं दुर्वासुग्र्यं दुरासदं द्रां दूतं दूतप्रियं दुष्यं दुःशत्रं दोषितरजबं दूरं दुरतमं दुर्भावं दुरागं च दुरङ्गमं द्रां देवार्चजं देवपं देवं देयज्ञं देवदोत्तमं देहज्ञं देहिनं देशं देशिकं देहीवनं द्रां दैन्यं दैन्यहरं देवं दैन्यतं देविकान्तकं दैत्यघ्नं देवतं दैर्घ्यं देवज्ञं देहिकार्दितं द्रां दोषघ्नं दोषदं दोषं दोषित्रं दोषद्वान्विदं दोषज्ञं दोपहं दोषेन् बन्धुरदोज्ञं तदोहदं द्रां दौरात्मज्ञं दौरमनस्यं हरं दौर्भाग्यमोचनं दोष्टत्रं दोश्चकुलं दोषं हरं द्यौरदभञ्जनं द्रां दण्डज्ञं दण्डिनं दण्डं दर्पघ्नं दम्भिशासनं दन्त्यासं दन्तुरं दंशिघ्नं दण्डज्ञं च दण्डनं द्रां अनन्तानन्तनामानि सन्ति ते मन्तविक्रमं वेदाम्बे चकितो यत्र नुर्वादुर्हुग्गका कथा द्रां दत्तं वन्दे दशातीतं दयाभेदहनं दमं दक्षं दरघ्नं दस्युघ्नं दर्शं दर्पहरं दवं द्रां दातारं दारुणं दान्तं दास्यादं दानतोषणं दानं दावप्रियं दावं दासत्रं दारवर्जितं द्रां दीप्तं दिवसपं दिस्तं दिव्ययोगं दिगम्बरं दिव्यं दिष्टं दिनं दिश्यं दिव्याङ्गं दिर्जिदार्जितं द्रां दीपनं दधितं दीप्तं दीर्घं दीपं च दीप्तगुं दीनसेव्यं दीनबन्धुं दीक्षादं दीक्षितोत्तमं द्रां दुर्नेयं दुर्गहं दुर्गं दुर्गेशं दुःखभञ्जनं दुष्टघ्नं दुग्धपं दुःखं दुर्वासुग्र्यं दुरासदं द्रां दूतं दूतप्रियं दुष्यं दुःशत्रं दोषितरजबं दूरं दुरतमं दुर्भावं दुरागं च दुरङ्गमं द्रां देवार्चजं देवपं देवं देयज्ञं देवदोत्तमं देहज्ञं देहिनं देशं
देशिकं देहि जीवनं द्रां दैन्यं दैन्यहरं देवं दैन्यतं देविकान्तकं दैत्यघ्नं देवतं दैर्घ्यं देवज्ञं देहिकार्दितं द्रां दोषघ्नं दोषदं दोषं दोषित्रं दोषद्वान्विदं दोषज्ञं दोपहं दोषे बन्धुरदोज्ञं तदोहदं द्रां दौरात्मज्ञं दौरमनस्यं हरं दौर्भाग्यमोचनं दोष्टत्रं दोश्चकुलं दोषं करं द्यौरदभञ्जनं द्रां दण्डज्ञं दण्डिनं दण्डं दर्पघ्नं दम्भिशासनं दन्त्यासं दन्तुरं दंशिघ्नं दण्डज्ञं च दण्डनं द्रां अनन्तानन्तनामानि सन्ति ते मन्तविक्रमं वेदाम्बे चकितो यत्र नुर्वादुर्हुग्गकाकथा द्रां दत्तं वन्दे दशातीतं दयाभेदहनं दमं दक्षं दरघ्नं दस्युघ्नं दर्शं दर्पहरं दवं द्रां दातारं दारुणं दान्तं दास्यादं दानतोषणं दानं दावप्रियं दावं दासत्रं दारवर्जितं द्रां दीप्तं दिवसपं दिस्तं दिव्ययोगं दिगम्बरं दिव्यं दिष्टं दिनं दिश्यं दिव्याङ्गं दिर्जिदार्जितं द्रां दीपनं दधितं दीप्तं दीर्घं दीपं च दीप्तगुं दीनसेव्यं दीनबन्धुं दीक्षादं दीक्षितोत्तमं द्रां दुर्नेयं दुर्गहं दुर्गं दुर्गेशं दुःखभञ्जनं दुष्टघ्नं दुग्धपं दुःखं दुर्वासुग्र्यं दुरासदं द्रां दूतं दूतप्रियं दुष्यं दुःशत्रं दोषितरजपं दूरं दुरतमं दुर्भावं दुरागं च दुरङ्गमं द्रां देवार्चजं देवपं देवं देयज्ञं देवदोत्तमं देहज्ञं देहिनं देशं देशिकं देहि जीवनं द्रां दैन्यं दैन्यहरं देवं दैन्यतं देविकान्तकं दैत्यघ्नं देवतं दैर्घ्यं देवज्ञं देहिकार्दितं द्रां दोषघ्नं दोषदं दोषं दोषित्रं दोषद्वान्विदं दोषज्ञं दोपहं दोषे बन्धुरदोज्ञं तदोहदं द्रां दौरात्मज्ञं दौरमनस्यं हरं दौर्भाग्यमोचनं दोष्टत्रं दोश्चकुलं दोषं करं द्यौरदभञ्जनं द्रां दण्डज्ञं दण्डिनं दण्डं दर्पघ्नं दम्भिशासनं दन्त्यासं दन्तुरं दंशिघ्नं दण्डज्ञं च दण्डनं द्रां अनन्तानन्तनामानि सन्ति ते मन्तविक्रमं वेदाम्बे चकितो यत्र नुर्वादुर्हुग्गकाकथा द्रां दत्तं वन्दे दशातीतं दयाभेदहनं दमं दक्षं दरघ्नं दस्युघ्नं दर्शं दर्पहरं दवं द्रां दातारं दारुणं दान्तं दास्यादं दानतोषणं दानं दावप्रियं दावं दासत्रं दारवर्जितं द्रां दीप्तं दिवसपं दिस्तं दिव्ययोगं दिगम्बरं दिव्यं दिष्टं दिनं दिश्यं दिव्याङ्गं दिर्जिदार्जितं द्रां दीपनं दधितं दीप्तं दीर्घं दीपं च दीप्तगुं दीनसेव्यं दीनबन्धुं दीक्षादं दीक्षितोत्तमं द्रां दुर्नेयं दुर्गहं दुर्गं दुर्गेशं दुःखभञ्जनं दुष्टघ्नं दुग्धपं दुःखं दुर्वासुग्र्यं दुरासदं द्रां
दूतं दूतप्रियं दुष्यं दुःशत्रं दोषितरजपं दूरं दुरतमं दुर्भावं दुरागं च दुरङ्गमं द्रां देवार्चजं देवपं देवं देयज्ञं देवदोत्तमं देहज्ञं देहिनं देशं देशिकं देहि जीवनं द्रां दैन्यं दैन्यहरं देवं दैन्यतं देविकान्तकं दैत्यघ्नं देवतं दैर्घ्यं देवज्ञं देहिकार्दितं द्रां दोषघ्नं दोषदं दोषं दोषित्रं दोषद्वान्विदं दोषज्ञं दोपहं दोषे बन्धुरदोज्ञं तदोहदं द्रां दौरात्मज्ञं दौरमनस्यं हरं दौर्भाग्यमोचनं दोष्टत्रं दोश्चकुलं दोषं हरं द्यौरदभञ्जनं द्रां दण्डज्ञं दण्डिनं दण्डं दर्पघ्नं दम्भिशासनं दन्त्यासं दन्तुरं दंशिघ्नं दण्डज्ञं च दण्डनं द्रां अनन्तानन्तनामानि सन्ति ते मन्तविक्रमं वेदाम्बे चकितो यत्र नुर्वादुर्हुग्गका कथा द्रां दत्तं वन्दे दशातीतं दयाभेदहनं दमं दक्षं दरघ्नं दस्युघ्नं दर्शं दर्पहरं दवं द्रां दातारं दारुणं दान्तं दास्यादं दानतोषणं दानं दावप्रियं दावं दासत्रं दारवर्जितं द्रां दीप्तं दिवसपं दिस्तं दिव्ययोगं दिगम्बरं दिव्यं दिष्टं दिनं दिश्यं दिव्याङ्गं दिर्जिदार्जितं द्रां दीपनं दधितं दीप्तं दीर्घं दीपं च दीप्तगुं दीनसेव्यं दीनबन्धुं दीक्षादं दीक्षितोत्तमं द्रां दुर्नेयं दुर्गहं दुर्गं दुर्गेशं दुःखभञ्जनं दुष्टघ्नं दुग्धपं दुःखं दुर्वासोग्र्यं दुरासदं द्रां दूतं दूतप्रियं दुष्यं दुःशत्रं दोषितरजपं दूरं दुरतमं दुर्भावं दुरागं च दुरङ्गमं द्रां देवार्चजं देवपं देवं देयज्ञं देवदोत्तमं देहज्ञं देहिनं देशं देशिकं देहि जीवनं द्रां दैन्यं दैन्यहरं देवं दैन्यतं देविकान्तकं दैत्यघ्नं देवतं दैर्घ्यं देवज्ञं देहिकार्दितं द्रां दोषघ्नं दोषदं दोषं दोषित्रं दोषद्वान्विदं दोषज्ञं दोपहं दोषे बन्धुरदोज्ञं तदोहदं द्रां दौरात्मज्ञं दौरमनस्यं हरं दौर्भाग्यमोचनं दोष्टत्रं दोश्चकुलं दोषं हरं द्यौरदभञ्जनं द्रां दण्डज्ञं दण्डिनं दण्डं दर्पघ्नं दम्भिशासनं दन्त्यासं दन्तुरं दंशिघ्नं दण्डज्ञं च दण्डनं द्रां अनन्तानन्तनामानि सन्ति ते मन्तविक्रमं वेदाम्बे चकितो यत्र नुर्वादुर्हुग्गका कथा द्रां दत्तं वन्दे दशातीतं दयाभेदहनं दमं दक्षं दरघ्नं दस्युघ्नं दर्शं दर्पहरं दवं द्रां दातारं दारुणं दान्तं दास्यादं दानतोषणं दानं दावप्रियं दावं दासत्रं दारवर्जितं द्रां दीप्तं दिवसपं दिस्तं दिव्ययोगं दिगम्बरं दिव्यं दिष्टं दिनं दिश्यं दिव्याङ्गं दिर्जिदार्जितं द्रां दीपनं दधितं दीप्तं दीर्घं दीपं च दीप्तगुं
दीनसेव्यं दीनबन्धुं दीक्षादं दीक्षितोत्तमं द्रां दुर्नेयं दुर्गहं दुर्गं दुर्गेशं दुःखभञ्जनं दुष्टघ्नं दुग्धपं दुःखं दुर्वासुग्र्यं दुरासदं द्रां दूतं दूतप्रियं दुष्यं दुःशत्रं दूषितरजपं दूरं दुरतमं दुर्भावं दुरागं च दुरङ्गमं द्रां देवार्चजं देवपं देवं देयज्ञं देवदोत्तमं देहज्ञं देहिनं देशं देशिकं देहजीवनं द्रां दैन्यं दैन्यहरं देवं दैन्यतं देविकान्तकं दैत्यघ्नं देवतं दैर्घ्यं देवज्ञं देहिकार्दितं द्रां दोषघ्नं दोषदं दोषं दोषित्रं दोषद्वान्विदं दोषज्ञं दोपहं दोषे बन्धुरदोर्ज्ञं तदोहदं द्रां दौरात्मज्ञं दौरमनस्यं हरं दौर्भाग्यमोचनं दोष्टत्रं दोश्चकुलं दोषं हरं द्यौरदभञ्जनं द्रां दण्डज्ञं दण्डिनं दण्डं दर्पघ्नं दम्भिशासनं दन्त्यासं दन्तुरं दंशिघ्नं दण्डज्ञं च दण्डनं द्रां अनन्तानन्तनामानि सन्ति ते मन्तविक्रमं वेदाम्बे चकितो यत्र नुर्वादुर्हुग्गका कथा।